ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं च। कल्यता मम पुरुषवतावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमै प्राप्लवादिनियमै च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत् यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्त्रराद्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटा वयमभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्सम तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्यमभ्यसन निर्भरो लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः रुन्नयत्युज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीमूर्ध्वतः करणैर्निरीयते अग्निवासरवलर्क्षपक्षगै रुत्तरायणजुषा च दैवतैः पापितोरविपदं भवत्परः मोदवान् ध्रुवपदान् पदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मणाद्यते ईयते उपाश्रयस् ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वाम् तत्र वा तव पदे तवावसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरो विमुच्यते सौविभिद्य जगदण्डमोजसाम् तस्य चक्षिति पयो महो निलद् यो महत् प्रकृति सुप्त कावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशि व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चिरन्तमनिलेश पाहि माम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्य रुद्रविकृतौ त्वय्या गतायालयम् नो मृत्युश्च तदामृतञ्ज समभून् नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताखिल परानन्द प्रकाशात्मना
कालकर्म गुणाश्च जीवनिवः विश्वं च कार्यविभो चिल्लीलारतिमेयुषु त्वयि तदा निर्लीना तामाययुः तेषा नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः एवञ्च द्विपराधकला विगत वीक्षांसि शुक्षात्मिकाम् बिभ्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयम् मायाथः खलु कालशक्तिरखिला दृष्टौ स्वभावोऽपि च प्रादुर्भूय गुणान् विकासविदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् स विकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमाति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता मासाद्य वैकारिकः भूयस्तैजस तामसा विति भवन् नाध्येन सत्त्वात्मनाम् वह्नीन्द्राच्युतं मानिनो कृतदिशा वार्तार्कपाशश्विनः वह्नीन्द्राच्युतमित्रकान् विदुविदिश श्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहङ्कृति मिलच्चित्ताख्य वृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् तत्त्वांश एव सृजत् जातस्तेजसतो दशेन्द्रियगणस्तत्ताम संशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्य गन्धं महीम् एवं माध्वपूर्वपूर्वकलनादाद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्तदेन्द्रियगणा देवाश्च जातः पृथक् नोषे कुर्भुवनाण्ड निर्मितिविधौ देवैरमिभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यदाः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्बिन्धन्न कृता चतुर्दशां जगद्रूपौ विराडः वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेष जीवात्मकः निर्बाक्तोऽसि पुराधिपसमां त्रायस्व सर्वामयात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्
एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमतो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवा महत्त्वमुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयता मयतनो जगदाश्रितैरप्यन्ये निबद्ध वपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव गणास्तव केशपाशाः उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशो श्रीयुगलन् तव नासिके द्वे लोपत्रपे च भगवन्नदरोत्तरौष्टौ तारागणाश्च दशनाशमाश्च दंष्ट्राम् माया विलास हसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्त पंक्तिः सिद्धादयस्वरगणा मुकरन्ध्रमग्निः देवा भुजास्तनयुगन् तव धर्म देवः पृष्टं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्र निवहा वसनन्तु सन्ध्ये क्षेप प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणा पदयो न कास्ते हस्तिष्ठ सैन्धव मुखागमनन्तु कालः विप्रादिवर्ण भवनौ वदनाब्ज बाहू चारूरुयुग्मचरणं करुणाम्बुदेते संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः ईदृग्जगन्मय वपुस्तव कर्म भाजां जीयादिदौ भाजं कर्म जीयादिदौ संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽसि कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमा जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्णभाजां कर्मावसाने समये स्मरणीयमाहुः तस्यान्तरात्म वपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्दिरोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकं यो भूत्पीतरजो रजो विकार विकसन्नानातिषारसः सोऽयं विश्वविसर्गदत्तहृदय सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विषयं चिन्ताकुलस्तस्तिवान् तावत्वं जगतां पतेत पतपेत् एवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वं तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दीक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यताम् दिव्यौ वर्षसहस्रमात तपसा
तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते बाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरि च यत्र परमद् ज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमनिः श्यामावदा तत्विषः नानाभूषणरत्नदीप्तितदिशो राजत् विमानालयाः भक्तिप्राप्त तथा विदो नतपदा दीव्यन्ति दिव्या जनाः तत्ते दाननिरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरभिव्रता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रिन् लथया विद्योतिता शान्तराम् त्वत्पादाम्बोज त्वत्पादाम्बुजसौरभैककुतुकाल् लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाद्यासितम् भास्वत्कोटिलसत्किरीटकटकात् या कल्पदी प्राकृति त्रिवत्साङ्कितमातकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्बोधकलाय कमलरुचिं चक्रेण चक्रं दिशाम् मुधारमन्दहसितस्यन्तप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् सृष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृत सम्भ्रमः कमलभूस्त्वत्पादपातोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतातिभवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष गिरं प्रतोष नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् नुल्लासयोलागताम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते